प्यारे भक्तों, कहते हैं कि सूर्य देव के मंत्रों का 108 बार जाप करने से हर मनोकामना पूरी हो जाती है। हर रविवार सूर्य मंत्र का जाप जरूर करना चाहिए। रविवार का दिन सूर्य देवता को समर्पित माना जाता है। कहते हैं सूर्य देव जीवन, स्वास्थ्य एवं शक्ति के देवता हैं। सूर्य की वजह से धरती पर जीवन बरकरार है। धार्मिक मान्यताओं के अनुसार अगर सूर्य देवता की आराधना सुबह सुबह की जाए तो उसका फल बेहद कल्याणकारी होता है। ऐसा कहा जाता है कि उपासना का फल जल्दी मिलता है। सूर्य देव की आराधना सिर्फ साधु संतों ने नहीं बल्कि प्रभु श्री राम ने भी की थी। कहते हैं जिनका सूर्य बलवान होता है उनके जीवन में परेशानियां नहीं आती हैं। धार्मिक मान्यताओं के अनुसार प्रतिदिन सूर्य पूजन और सूर्य मंत्र का 108 बार जाप करने से अवश्य ही मनुष्य को लाभ मिलता है। ऐसा भी कहा जाता है कि हर रविवार जो सूर्यदेव का पूजन और सूर्य मंत्र का जाप करता है तो उनकी मनोकामनाएं अवश्य ही पूरी होती हैं। प्यारे भक्तों, यदि आप सूर्यदेव के मंत्र को 108 बार जाप नहीं कर सकते हैं तो केवल मंत्र को मोबाइल पर चलाकर 108 बार सुन लीजिए, जिससे भगवान सूर्यदेव आपसे प्रसन्न हो जाएंगे। प्यारे भक्तों, चलिए मंत्र की शुरुआत करते हैं, जिसे आपको 108 बार सुनना है। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकंपये मां भक्त्या गृहाणार्घ्य दिवाकरः। ओम ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः। ॐ ऐहि सूर्य सहस्रांशु तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घ्य दिवाकरः।